ಆತ್ಮೀಯರೇ ನಮಸ್ಕಾರ ಜ್ಯೋತಿಷ್ಯ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನೆಲ್ಗೆ ಸ್ವಾಗತ ಈ ಕೂಡಲೇ ನಮ್ಮ ಜ್ಯೋತಿಷ್ಯ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ ಅನ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡ್ರಿ ಹಂಗೆ ಶೇರ್ ಮಾಡ್ರಿ ಲೈಕ್ ಮಾಡ್ರಿ ಅಭಿಪ್ರಾಯಗಳನ್ನು ಕಮೆಂಟ್ ಬಾಕ್ಸ್ನಲ್ಲಿ ತಿಳಿಸ್ರಿ ಮುಂದಿನ ನೋಟಿಫಿಕೇಷನ್ಗಾಗಿ ಬೆಲ್ ಬಟನನ್ನು ತಪ್ಪದ ಕ್ಲಿಕ್ ಮಾಡಿ गणनान्त्वगणपतिगृह्वामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्ोतिभिः सीतसादनम् आसत्येन रजस वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन स देवो याति भुवना विपश्यन् अग्निम् दोतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाञ्चतुष्पदमुत चद्विपदा निष्क्रितो यञ यज्ञियम् भागमेतुरायस्पोषाय जमानस्य सन्तु ॐ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः ओ प्यायस्व समेतु ते विश्वतः सोम वृष्णियम् भव अप्सु मे अब्रवेदन्तर्विश्वानि भेषजा अग्नि विश्वशम्भुवमापश्च विश्वभेषजीः गौरेमिमायसलीलानि तक्षती एकपदी द्विपदी स चतुष्पदी अष्टापदी नवपदि बभूवुषी सहस्राक्षरपरमे व्योमन् ओ अधिदेवता सहिताय सोमाय नमः ओ अग्निर्मूर्ध्वादिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुम्सि जिन्वती स्यो ना पृथिविभवा नृक्षरानिवेशनी यच्छ नः शर्म सप्रथा आह क्षेत्रस्य पतिनाभयगुम् हितेनेव जयामसि गामश्वम् पोषयित्मासनो मृडातीदृशे ओ अधिदेवताप्रत्यधिदेवतासहिताय अङ्गारकाय नमः ओ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते स गुंसु जेथामयम् च पुनः कृण्वगस्त्वापितरम् युवा न मन्वातागुम् स्येत्वयितम् इदम् विष्णुर्विचक्रमे पदम् समूढमस्य मूढमस्य सुरे विष्णोरराटमसि विष्णो ओः पृष्ठमसि विष्णोऽस्न्यत्रे एष्ठो विष्णो स्यूरसि विष्णो अर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओ प्रत्यधिदेवता सहिताय बुधाय नमः ओ बृहस्पते अतियदर्यो अर्हा अद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चपसर्त प्रजात तदस्मासुद्रविनन्दे हि चित्रम् इन्द्रमरुत्व इह पाहि अपि तस्य तव प्रणीति तव शूरशर्मन्नावि विवासन्ति कवयः सु यज्ञाः ब्रह्म जज्ञानम् प्रथमम् सुरुचो वेन आवह स बुद्धिया उपमा अस्य विष्ठा सतश्च योनिमसतश्च निमसतश्च अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ओ प्रवः शुक्राय भरद्वं भरद्वम् हव्यम् मतिम् चाग्नये सुपूतम् यो दैव्यानि मानुषा जनो गुंषी अन्तर्विश्वानि विद्मना जिगाति इन्द्राणीमासुनारिषु सुपत्नीमहमश्रवम् न ह्यस्य अपरम् च न जरसामरते पतिः इन्द्रम्बो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः ओ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शयोरभिस्रवन्तु महा प्रजापतेन त्वदेतान्यो विश्वजातानि परिता बभूव यत्कामास्ते जुगुमस्तन्नो अस्तु वयग्रस्यमपतयोरयीणा यमयमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आः कविशस्तावहन्ते न राजन् हविषमादयस्व ओ प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूति सदा वृधः mm. सखा कया सचिष्ठया वृता वायङ्गौः पृश्निरक्रमे पुनः पितरम् च यत्ते देवे निरृतिरबन्धदामग्रीवास्वविचत्यम् इदम् ते तद्विश्याम्यायुषो न मध्यादथा जीवः पितुमद्धि प्रमुक्तः ओ अधिदेवता प्रत्यधिदेवता सहिताय राघवे नमः केतुम् केतवे के पेशो मर्या अपेषसे समुषद्भिरजायथाः ब्रह्मा देवानाम् पदवेः कवीना मृषिर्विप्राणाम् मयुषो श्येनो गृधिरा नागस्वधितिर्वनागुम् सोमः पवित्रमत्येति रेभङ्गे सचित्र चित्रञ्चितयन्तमस्मे चित्रक्षत्रचित्रतमम् मयोधा चन्द्रम् रयिम् पूर्वीरम् ब्रहन्तम् चन्द्र चन्द्राभिर्गृणते यूवस्व ओ सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः ज्योतिषार नहीं बन